सहनावतु सहनौ भुनक्तु सह वीर्यं कर्वावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। अहम एकम ध्येय मंत्र वदामि सर्वे मिलित्वा वदन्तु। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् शुभं करोतु कल्याणम् आरोग्यं धनसम्पदम् शत्रुबुद्धिविनाशाय दीपज्योतिर्नमोऽस्तुते मुखं करोति वाचालम् पंगुं लंघयते गिरिं यत्कृपातमहं वन्दे परमानन्दं माधवम्। या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वक्रतुण्ड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। ओम शांति शांति शांति। आंखों खोली सको। अस्मिन् वर्षे अपि पंचविंशति अगस्त मासत 31 अगस्त पर्यन्तं समग्र भारतवर्षे संस्कृत सप्ताहस्य आयोजनं भविष्यति। आगच्छन्तु। संस्कृत पक्षोत्सवस्य भागरूपेण अद्य वयं संस्कृते बहविः प्रवृत्तिः करिष्यामः। संस्कृत सप्ताहे काः प्रवृत्त्यः भवितुं शक्नुवन्ति। संस्कृतम् एकल गीत स्पर्धा, संस्कृत समूह गीत गान स्पर्धा, श्रीमद् भगवद गीता श्लोक गान स्पर्धा, कथा कथन स्पर्धा, मम परिचय स्पर्धा, हास्य कणिका कथन स्पर्धा, संस्कृत गरबा नृत्यम एवं च सुभाषित कथन स्पर्धा इत्यादि स्पर्धा प्रयोजित्वा आयोजन कुर्मः। तो आज आटली प्रवृत्ति આપણે કરવાના છીએ, બરાબર? એમાં આપણે પહેલા મમ પરિચયથી શરૂ કરીશું। આપણા ધોરણ 6 ની વિદ્યાર્થીની બેન આવશે અને આપણી સમક્ષ મમ પરિચય રજૂ કરશે।